ऋषिभ्यर्व्याजावस्वन्याय च नमः स्रतस्य दीप्याय नमः ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च परजाय नमः मध्यमाय च वगल्भाय नमः घन्याभ्याय नमः सोऽभ्याय वृषर्याय नमः याम्याय दक्षेम्याय नमः पर्वज्याय च हल्याय नमः श्लोक्याय च अवधान्याय नमः पुण्याय च कक्षाय च नमः श्रवाय पदश्रवाय च नमः शशेनाय च शरथाय नमः शोराय च भिन्दते च नमः पर्मिने च परोधिने च नमः बिल्मिने च कवचने च नमः श्रुताय च सेनाय नमः दन्तभ्याय च हरण्याय नमः दृष्टमनुषाय नमः दोताय च प्रहिताय नमः लिङ्गने जयशतिमते च नमस्ते अक्षरे च वैजाय धिरे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय नमः काट्याय रेप्याय नमः सोऽध्यायस्य नमः नाद्यन्ताय नमः कोप्याय च पट्याय नमः वर्ष्याय च वर्षाय नमः मेघ्याय